नारायणाद्रुद्रो जायते नारायणादिन्द्रो जायते नारायणा प्रजापतय प्रजायन्ते नारायणात् द्वादशादित्या रुद्रा बसवः सर्वाणि यच्छन्तागुंसि नारायणादेव समुद्यन्ते नारायणा प्रणीयन्ते य एवं वेद इत्युपनिषत् अथ पुरुषो वै नारायणः ब्रह्मा च नारायणः शिवश्च नारायणः शक्रश्च नारायणः नारायण एवेदं सर्वं यद्भूतं यच्च भव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः नद्वितीयोऽस्ति कच्चित् सविष्णुरेव भवति य एवं वेद इत्युपनिषत् ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदम् यो वै नारायणस्याष्टाक्षरं पदमध्येति अनबभ्रुवः सर्वमायुरेति विन्दते प्राजापत्यं रायस्पोषं गोपत्यं ततो मृतत्वमश्नुते इति य एवं वेद इत्युपनिषत् प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति तानेकधा समभवत्तदेततोमिति यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात् ओं नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति तदिदं पुण्डरीकं विज्ञानघनं तस्माद्दडिदाभं मात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्तमेकं नारायणं कारणरूपमकार परब्रह्मो एतत् अदर्वशिरो अधीयते प्रातरदीयानो रात्रिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति माध्यन्दिनमादित्यापि मुखो धीयानः पञ्चपातक उपातका अप्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति य एवं वेद इत्युपनिषत् अथादश्रीमद्वयोत्पत्तिः वाक्यो द्वितीयः षट्पदानि अर्थादश पञ्चविंशत्यक्षराणि पञ्चदशाक्षरं पूर्वं नवाक्षरं प्रथमपदे प्रथमद्वितीये तृतीये चतुर्थे स्त्र्यक्षराणि पञ्चाक्षरं पञ्चमम् अक्षरः षष्ठः एकाक्षरः प्रथमः चतुरक्षरः तृतीयः चतुर्थपञ्चम षष्ठ सप्तमेते स्त्र्यक्षराणि अष्टमो अक्षरः चतुर्थः द्व्यक्षरो नवमे एतन्मन्त्रस्य प्रपत्तिः पूर्वो नारायण प्रोक्तो अनातिशुद्धो मन्त्ररत्नः सदाचार्यमूलः आचार्यो वेदसम्पन्नो विष्णुभक्तो विमत्सरः मन्त्रज्ञो मन्त्रभक्तश्च सदा मन्त्राष्टयशुचिः गुरुभक्तिसमायुक्तः पुराणज्ञो विशेषतः एवं लक्षणसम्पन्नौ गुरुरित्यभिधीयते यच्च कृदुच्चारणे संसारविमोचनं भवति सप्तजन्मकृतं पापं तत्क्षणादेव नश्यति सर्वपुरुषार्थसिद्धिर्भवति सर्ववेदपारायण पुण्यं लभते श्रीमन्नारायणस्य प्रियो भवति य एवं वेद इत्युपनिषत् स एष महानजात्मान्नादो विन्दते वसु यो ब्रह्माणं विददाति पूर्वं यो वै वेदां च प्रहिणोति तस्मै तगं हि देवमात्मबुद्धिप्रसादं मुमुक्षुर्वै शरणमहं प्रपद्ये इत्यथा होवाच पुष्टुशयनं प्रपद्ये
सद्गुरून् प्रपद्ये सात्विकान् प्रपद्ये वाचो मां प्रपद्ये प्राणायामं प्रपद्ये प्रणवं प्रपद्ये श्रद्धान् प्रपद्ये भागवताय प्रपद्ये भक्तान् प्रपद्ये ओम प्रपद्ये श्रीं प्रपद्ये श्रियं प्रपद्ये तद्देवा दिव्यगायत्र्यां च प्रपद्ये इति सदेव भूतं तद्भासितव्यं सत्यं तद्वयं श्रीमन्नारायण चरणौ शरणं प्रपद्ये श्रीमते नारायणाय नमः कं वायु कं पुराणं कमितिहस्माः गव्यव्यायनी पुत्रः वेदोऽयं ब्राह्मणा विदुः वेदेनानेन वेदितव्यं य एवं वेद इत्युपनिषत् अथ कर्माण्याचाराद्यानि गृह्यन्ते उदकेन पूर्वपक्षाः पुण्याहेषु कार्याणि यज्ञोपवीतिना प्रदक्षिणं तं दृष्ट्वा शत्रुघ्नतारं महर्षीणां सुगावहं बभूव दृष्टा वैदेही भर्तारं परिषस्वजे तासामाविरभूच्छौरिस्मयमानमुखाम्बुजः पीताम्बरधरस्तग्वी साक्षात् मन्मथमन्मथः परित्राणाय साधूनां विनाशाय दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे वैकुण्ठे तु परे लोके श्रियासार्धं जगत्पतिः आस्ते पुत्रचिन्त्यात्मा भक्तैः भागवतैः सह वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशमो देवो न भूतो न भविष्यति मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करणी तीरे रमया सह मोदते पुण्डरीकधरस्तीरे विमाने सात्विकाह्वये तिल्लीवनसमाकीर्णे चित्रकूटे मनोहरे कण्वस्य वरदानार्थम् आगच्छत् पुरुषोत्तमः गोविन्दराजो भगवान् पुराणो भक्तवत्सलः उमापतिश्च तत्रैव हरिर्दर्शनलालसः गोविन्दराजपादाग्रे स्थित्वा ताण्डवमाचरत् करोति तस्य पाद